शमनेरकाभं श्रीपते पादपंकजं नमा जांबूनदांबराधारं नितंबं चिंत्यमीशितुः स्वर्णमञ्जीरसंवेतं आरूढं जगदंबया उदरं चिंत्यमीशस्य तनुत्वेऽप्यखिलं भरं वलित्रयांकितं नित्यं उपगूढं श्रियैकया स्मरणी यमुरो विष्णोः इंदिरा वासमीशितुः अनंतमंतवदिव भुजयोरंतरंगतम् इति पञ्चश्लोकाः अभूवन्। अधुना अक्षयतृतीया इति दिनविशेषः अस्ति। अक्षयतृतीया नाम क्षयः नाम नाशः इति अर्थः। क्षयः नाम नाशः डिस्ट्रॉय इति अर्थः। यस्य नाशः न भवति न भविष्यति च। यस्य नाशः संप्रति न भवति न भविष्यति च भविष्यत्काले। इन फ्यूचर आल्सो देयर विल बी नो डिस्ट्रॉय इट विल नॉट गेट डिस्ट्रॉय। तादृश दिन विशेषः अद्य अक्षय तृतीया इति पंडिताः विद्वज्जनाः वदन्ति। अर्थात् अधुना यदि अस्माभिः दानादिकं क्रियते चेत् तदा दानः दानं अक्षयं भवति। यदि अस्माभिः यत्किञ्चित् पुण्यसंपादनं क्रियते चेत् तदा तदपि अक्षयं भविष्यति। यदि अस्माभिः किमपि अध्ययनं भवति चेत् तदपि अक्षयं भविष्यति। अर्थात् अस्माभिः न कदाचन न विस्मृतो भवेत् इति तस्य अर्थः। तस्मादेव वयम् अधुना मध्वाचार्याणां भक्तिपथे विद्यमानग्रन्थं द्वादशस्तोत्रं सम्प्रति पठामः। यतोहि महत् पुण्यलाभाय महते पुण्यलाभाय भविष्यति इति अभिप्रायेण वयं सर्वे अधुना द्वादशस्तोत्रस्य तत्र उपगूढं श्रियैकया इति चतुर्थश्लोके यद्वर्तते उपगूढं श्रियैकया इति यद्बलं वर्तते तस्य चिन्तनं सम्प्रति कुर्मः। अर्थात् उपगूढं श्रियैकया अत्र श्रियैकया इत्यत्र पदच्छेदः कथं भवति? श्रिया एकया श्रियैकया अत्र वृद्धिसन्धिः अभवत्। श्रिया यकारोत्तर आकारः वर्तते तत्परे एकारः वर्तते द्वयोः अपि मिलित्वा ऐकारः भविष्यति। अर्थात् वृद्धिसन्धिः अत्र जातः। तस्मात् श्रिया एकया इति अस्माभिः पदच्छेदः करणीयः। तदा किम् अर्थः कः इति चेत् केवलम् अत्र वलित्रयाङ्कितं नित्यम् उपगूढं श्रियैकया इति श्लोके तावत् वर्तते। वलित्रयाङ्कितम् इति अन्यत् पदम्, तदनन्तरं नित्यमिति यद् पदं वर्तते तत् आभिः पदैः अस्माभिः योजना करणीया। अर्थात् एकया नित्यं एकया श्रिया उपगूढम् इति अस्माभिः अन्वयः करणीयः। नित्यं शब्दः श्रियैकया शब्दः सम्बन्धः वर्तते। सम्बन्ध श्रियैकया इति शब्दैः नित्यपदस्य सम्बन्धः अर्थात् अन्वयः कर्तव्यः। अर्थात् किं भवति तदा? सर्वदा अर्थात् भूतवर्तमानभविष्यत्कालयोः सर्वदा एकया श्रिया केवलं लक्ष्म्या एव सः उपगूढः भवति इति अर्थः।
अर्थात नित्यम इति पदादाने पदस्य अदाने तदा यदा कदा वा अथवा यस्मिंश्चित् यस्मिन् कस्मिन् दिने वा अथवा यस्मिन् कस्मिन् समये वा लक्ष्म्या उपगूढः इति अर्थः स्यात् तान भगवान् नारायणः सर्वदा लक्ष्म्या एव उपगूढः भविष्यति न कयापि अन्यया लक्ष्म्यातिरिक्तया न कयापि अन्यया सः उपगूढः भविष्यति सर्वदा लक्ष्म्या सहितं सहितः नारायणः एव उपगूढः भविष्यति अर्थात् उपगूढः अस्मिन् श्लोके अर्थः उपगूढः नाम कः इति चेत् आलङ्गितः आलङ्गितः आलिंग आलंगितः आलिंगनम यस्य आलिंगनम आलिंगनम आहा आलिंगितः अथवा आलिंगन भूतः इति अस्माभिः चिन्तनीयम् अर्थात यस्य आलिंग येन साकं आलिंगनम भविष्यति तदा किं भवति सा अत्र आगत्य अस्माकं उदरस्य उदरमपि सः सा गृह्णाति तदेव आलिङ्गनं खलु यदा या काचन वा अत्र आगत्य अस्मान् आलिङ्गति चेत् तदा अस्माकम् उदरमपि तया गृह्यते आदर्शरीत्या लक्ष्म्या गृहीतः यः उदरः भगवतः उदरः वर्तते तादृशम् उदरं नमामि इति अत्र अर्थः इत्युक्ते उदरं शब्दः अपि तत्र सम्बन्धः श्रियायिकया सम्बन्धः अत्र उदरशब्दः वर्तते खलु तस्य विशेषणानि कानि विशेषणानि ईशस्य चिन्त्यम् इति एकं विशेषणं तनुत्वेऽपि अखिलं भरम् इति उदरस्य विशेषणं वलित्रयाङ्कितम् उदरं नमामि इति अपरं विशेषणं नित्यं श्रियैकया उपगूढं उदरं नमामि इति चतुर्थ विशेष चतस्रः विशेषणानि तत्र आम् आम् चत्वारो विशेषणानि उदरपदस्य चत्वारो विशेषणानि उदरपदस्य ईशस्य चिन्त्यं नाम चिन्तयितुं योग्यः अयम् उदरः अयं अपि च तनुत्वेऽपि अखिलं भरम् तनुः नाम कृशः इत्यर्थः लघुः इत्यर्थः वस्तुतः उदरः अत्यन्तं कृशः भवति तापि अखिलं भरम् भेदः वर्तते आम् सर्वदा तं धारयति अतः अखिलं भरः उदरः तादृशम् उदरं नमामि वलित्रयाङ्कितं रेखात्रयेण युक्तम् इति अर्थः वलिः नाम रेखा वस्तुतः वलिः कथं गुणः भवेत् भगवतः सद्गुणः सद्गुणेषु अन्यतमः कथं भवेत् इति अस्माकं प्रश्नः कुत इति चेत् यः यः बलिष्ठः भवति तस्य पैक्स् इति यद्वदति सर्वे सिक्स् पैक्स् इति यद्वदति तद् अलङ्कारप्रायः इति सर्वे जानन्ति परन्तु सः अलङ्कारप्रायः न भगवतः द्वात्रिंशल्लक्षणेषु भगवतः द्वात्रिंशल्लक्षणानि सन्ति तेषु लक्षणेषु वलित्रयाङ्कितत्वम् एकं लक्षणं रुद्रस्यापि सम्पूर्णलक्षणानि न सन्ति उदरं एक्चुअली सी हियर दे आर् प्रेयिङ्ग् अबौट् स्टमक् इसन्ट् इट् सो हौ द स्टमक् इस् देयर् मीन्स् Totally four visheshanas, four adjectives were given here.
mentioned here. The first one is Ishasya Chintyam Iti. It means we have to, Chintyam means, what we can say? Object of meditation. Thinkable. Yeah, thinkable. It is thinkable. Or what we can say, Chintyam? The object? The object to meditate upon? Meditatable. Yeah, who is this? It's one also, our friend. Okay, yeah, meditatable. It's meditatable. Anna. Yeah, it is meditatable. And tanutve api akhilam bharam. Actually, it is very thin. The stomach is very thin. Even though it includes, it includes all the universe. After when pralaya will happen, then it includes each and everything which is there in our universe. So the Bhagavan will keep all the universe in his stomach. That's why he is known as Akhilam Bhara, Akhilam Bibhrati. Okay, everything he will destroy, and he takes everything, and he will keep in his stomach. Bhagavad Gita, Anoraniyan Mahato Mahiyan. Yes? Yeah. This shloka. Satyam. I couldn't understand what you said, did you say about Rekha? Rekha, yeah. Next I will come to Valitrayankita. Actually, Vali means Rekha. It means a single line which we can see in our forehead. Isn't it? If we do like this, then there will be Rekha in our forehead. Isn't it? In the same way, yeah, like that Rekha, it will be there in his stomach also, on his stomach also. And it is Alankara. It is a good thing that which is a Lakshana of Bhagavan, Sri Narayana. Spashtam? Abhut. Na abhut, actually. Tad samskrita bhashayam eva vaktum shakyate iti mama abhipraya. Kim kim punaha? Wait, once I will check. Wait for a second. Анна, вам все понятно? Харе Кришна. See, Валихи means natural line or folds of skin on our body. Natural line or folds of skin. Вы меня спрашиваете, Понятно всем про поводу Вали Троянки там? Кто-то говорил про ладно. Линия на животе. Это линия на животе, складки, которая является украшением. Они являются одним из 32 украшений Господа. Угу. Всем понятно, да? Да, yeah, это I have sent in a chat box. I think you can see there. Have you seen? I think you are muted. Okay. So, Valitrayankitam, like this, three lines are there on the stomach of Bhagavan Sriman Narayana. Okay?
And Shriyaika, Nityam Shriyaikaya Upagudham, always he hugs Lakshmi Devi, only by Lakshmi Devi. Okay, always he hugs only Lakshmi Devi. Am citeami samskritena agre api tetu. Yada yada alinganam bhavati tada yaha alinganam karoti saha tasya udaram api grandhati tad jayate ev alingana samaye asmakam udaram api alingana karena grahyate ev tatha Lakshmiya alingat alingitaha saha bhagavan tasya udaram tadrisham udaram namami iti artha. Spashto. Atayeva Bhagavad Gita ram api Vishnuna sahita dhyata sapi tushtim param gatim iti artra kanchana shlokaha vartata. Yada vayam Vishnoho jhanam kurumaha तदा अवश्यम लक्ष्म्याः अपि ध्यानम् अस्माभिः कर्तव्यमेव यदा वयं भगवतः ध्यानम् भगवद्ध्यानम् भगवद्मूर्तिं चिन्तयामः तदा सर्वत्र सर्वदा लक्ष्म्याः आराधनम् अपि अस्माभिः करणीयम् इति भगवद्गीतायां स्पष्टतया उक्तम् यतो हि भगवान् नारायणः लक्ष्म्यारहितेन लक्ष्मीरहितेन सह न भवति लक्ष्मीदेवी अपि भगवद्रहितेन सापि न भविष्यति भवति च द्वावपि उभावपि मिलित्वा सर्वदा ते भवतः एव लक्ष्म्याः नित्याभियोगिनी इत्यपि नामान्तरमस्ति नित्य अभियोगिनी वियोगः नाम सेपरेशन वियोग मीन्स ऑलवेज दे विल बी टुगेदर अतः एव लक्ष्म्याः नित्याभियोगिनी इति नामान्तरम् अपि अस्ति अत्र तदेव उक्तं श्रीमदाचार्यैः उपगूढं श्रीयैकया नित्यं इति सर्वदा सह भगवान् लक्ष्मी युतः एव भवति इति तदनन्तरं स्मरणीयमुरो विष्णोः इन्दिरा वासं ईशितुः प्रथमतः एतत् जानीमः उरः नाम किं वक्षप्रदेशः भगवतः वक्षप्रदेशः तत् उरः भवति उरः नाम हार्ट् इति एतत् प्रदेशः वक्षः उरः इति कथ्यते च उरः विष्णोः उरः नारायणस्य वक्षप्रदेशः तत्रैव उक्तं विष्णोः स्मरणीयमुरो विष्णोः इति स्मरणीयम् अर्थात् किं स्मर्तुं योग्यः अयम् उरः स्मर्तुं योग्यः अयम् उरः तदनन्तरम् इन्दिरावासम् इन्दिरा नाम का लक्ष्मी लक्ष्मीदेवी आम् सत्यं सत्यम् इन्दिरा लोकमातामा रमा मङ्गलदेवता भार्गवी लोकजननी क्षीरसागरकन्यका एतानि सर्वाणि नामानि लक्ष्म्याः एव इन्दिरा इति लक्ष्म्याः अपरं नाम इन्दिरावासम् अर्थात् लक्ष्म्याः वासस्थानं भवति विष्णोः वक्षप्रदेशः अनेन किं ज्ञायते भगवान् सर्वदा लक्ष्मीदेवीं स्वहृदये स्वहृदयकमले निक्षिपति अस्माभिः चिन्तनीयम् लक्ष्म्याः वासस्थानं भगवतः वक्षप्रदेशः उरः इति चेत् भगवान् सर्वदा लक्ष्मीं स्वमनसि स्वहृदये धरति
चिंतयते प्रेमं करोति बहिहि अंतः च महोदयः एतत् अर्थः बहिहि अंतः अपि लक्ष्मी विष्णोः बहिहि अंतः आम सत्यम् कुत इति चेत् बहिहि इति यदा भवद्भिरुक्तं सत्यं कुतः इति चेत् बहिरपि स्वहृदये स्वहृदयस्थाने लक्ष्म्याः चिह्नं भवति लक्ष्म्याः चिह्नं भवति यदि वयं यदि भवद्भिः तिरुपतिक्षेत्रे वेङ्कटेश्वरस्य दर्शनं भवद्भिः क्रियते चेत् तत्रापि वेङ्कटेश्वरस्य हृदयस्थाने लक्ष्म्याः मूर्तिः वर्तते लक्ष्म्याः चिह्नं भवति अतः इन्दिरावासम् इति आचार्यैः अद्वाचार्यैः अत्र वर्णितम् ईशितुः तादृश ईशितुः अत्रापि ईशितुः यथा चिन्त्यमीशितुः इति वर्तते खलु अत्रापि इन्दिरावासमीशितुः ईशितृशब्द धातुः इति षष्ठी विभक्तौ यथा भवति तद्वदत्रापि ईशितृशब्द षष्ठी विभक्तौ ईशितुः इति भवति भगवतः इति अर्थः अनन्तरम् अन्तम् अन्तवदिव भुजयोः अन्तरं गतम् इति अत्र उक्तम् वस्तुतः भगवतः हृदयस्थानं यद्भवति सः अनन्तः अर्थात् किम् अनन्तशब्दस्य व्युत्पत्तिम् अत्र पश्यामः न विद्यते अन्तः यस्य सः अनन्तः न विद्यते अन्तः यस्य सः अनन्तः अर्थात् यस्य पदार्थस्य यस्य वस्तुनः अन्तः न भविष्यति सः अनन्तशब्देन कथ्यते अत्र भगवतः हृदयमपि अतीव विस्तृतः भवति अतीव विशालः भवति अतीव व्यापकः भवति तस्मात् वस्तुतः भगवतः हृदयम् अनन्तं भवति तस्य अन्तः नास्ति अपि च भवान् शृणोति एव सहस्रशीर्षा पुरुषः सहस्राक्षसहस्रपात् इति पुरुषसूक्ते भवन्तः शृण्वन्ति अत्र सहस्रशब्दस्य किमर्थः अनन्तः इत्यर्थः सहस्रशब्दस्य न केवलं थौसण्ड् इति अर्थः किन्तु सहस्रशब्दस्य अनन्तः इति अर्थः तथा च भगवतः अनन्तरूपाणि सन्ति अनन्तचक्षूंषि सन्ति अनन्तस्वरूपाणि सन्ति अनन्तत्वेन वक्षाः अपि सन्ति तथा च वस्तुतः भगवतः वक्षप्रदेशः अनन्तः इति तु सर्वैरपि विदितमेव तथापि यदि वयं भगवतः मूर्तिं चिन्तयामः तस्य अन्तवदिव भासते तोहि वक्षस्य एतत् प्रदेशे वक्षस्य दक्षिणभागे भगवतः भुजः वर्तते वामभागे अपरः भुजः वर्तते तथा च अन्तः स्यादेव परन्तु मध्वाचार्याः वदन्ति अनन्तं भुजा अनन्तम् उरः सः अन्तः नास्ति तथापि भुजयोः अन्तरं गतम् उरः अन्तवदिव भासते इति ते वर्णयन्ति वस्तुतः अन्तः नास्ति तथापि यदि वयं चिन्तयामः तदा अन्तवदिव भासते यतोहि भुजयोः मध्ये वर्तते खलु अत्र एकः भुजः वर्तते अत्र एकः भुजः वर्तते तन्मध्ये
अयम वक्ष प्रदेशः भवति आच अस्यापि अन्तः वर्तते खलु इति यदि मूढः प्रश्नं करोति चेत् तदा अन्तः नास्ति अन्तः अस्ति इति भासते अन्तवदिव भासते इति मध्वाचार्यैः उक्तम् अर्थात् भगवतः वक्षप्रदेशस्य भगवतः प्रत्येकम् अवयवस्य च अन्तः नास्त्येव अतः एव ऋग्वेदे स्पष्टतया उक्तं सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपा इति बहुधा बहुधा उक्तं वेदेषु पुराणेषु भगवद्गीतायामपि पुत्रादिषु अपि दशरूपिणे शतसहस्ररूपिणे अविकारिणे स्फुटमनन्तरूपिणे स्फुटम् अनन्तरूपिणे भगवतः अनन्तरूपाणि यानि सन्ति तानि सर्वाणि अपि स्फुटतया भास वर्तन्ते स्पष्टं विद्यन्ते तानि रूपाणि इति सर्वत्र तस्य एव वर्णनं क्रियते न केवलं स्वरूपाणां किन्तु स्वरूपे विद्यमानानां प्रत्येक प्रत्येकम् अवयवानाम् अपि अनन्तत्वम् अस्ति स्वरूपाणि अनन्तानि भवन्ति चेत् तदा स्वरूपे विद्यमानं हस्तं वा नयनं वा वक्षः वा पुरः वा शिरः वा उदरं वा यत्किमपि यः कश्चन अपि भवेत् सर्वोऽपि अनन्तत्वेन वर्तते इति सूचनार्थम् अनन्तमन्तवदिव अनन्तं पुरः नमामि परन्तु अन्तवदिव भुजयोः मध्ये अन्तरं गतम् अर्थात् मध्ये गतं भासते इति अत्र अर्थः बहु सुन्दरं बहु सुन्दरम् आचार्य भाषा बहु मञ्जुला बहु गम्भीरा अवगतं वा सर्वैरपि ओल्गा ओल्गा महोदये महोदयया किञ्चित् किञ्चित् अवगतम् अया संस्कृतं न ज्ञायते वा किञ्चित् किञ्चित् सा तस्याः अध्ययनं केवलं चिन्तयामि एकवर्षपरिमितं भवति यदि संस्कृताध्ययनं करणीयं चेत् तर्हि अपरापि कक्षा स्वीकर्तुं शक्यते यदि संस्कृताध्ययनं क्रियते चेत् का कक्षा अस्माभिः एव प्रातःकाले क्रियते परन्तु तत् समाप्तौ अस्ति यतोहि जनवरी मासे अस्माभिः प्रारब्धम् तद् अत्र अस्मिन् मासे तत् समाप्यते यदि इच्छा अस्ति चेत् तदा यत्किमपि साहाय्यमपि कर्तुं शक्यते परन्तु नैके अन्तर्जाले बहवः वेब्सैट् इत्यादयः सन्ति संस्कृत बेसिक्स् इति अतीव आवश्यकः अत्र लिङ्गवचनविभक्त्यादयः धात्वादयः शब्दादयः इत्यादिकं सर्वमपि अपेक्षते यदि तस्य ज्ञानं न स्यात् तर्हि एतेषाम् अवगमनं न भविष्यति चिन्ता मास्तु आचार्य अग्रे कुरुताम् अथवा यदि शक्यते चेत् मया एकं फैल् अहं प्रेषयामि तत्र यदि भवन्तः दृष्ट्वा अध्येतुं शक्यते चेत् यत्किमपि तर्हि महते अनुकूल्य एव भवति अस्तु अहं सर्वेभ्यो प्रति
एकवारम् अत्र प्रदर्शयामि एकवारम् अत्र प्रदर्शयामि अस्तु Padmavati, с паштом этот сарвам виваранам? Если честно, последний текст, вот я его сейчас нету у меня перед глазами, что закончилась его остаться, но я, если честно, не очень его поняла. А сейчас? Надо это переслушать. А, просто. Угу. Этот моя ева нирмитамасти, если сахаджам бхавати чет, то рехи прешаям. सुलभतया ज्ञातुं शक्यते भवद्भिः आं महोदय वस्तुतः बहवः शिक्षणपद्धत्याः सन्ति एतत् चिन्ता मास्तु सर्वे एव जानन्ति परन्तु सर्वेषामेव अधिकारः भिन्नः सर्वेषां मनःशक्तिः भिन्नमस्ति अत एव अहं प्रथमतः केवलं पद्मवाचि अत्र निमन्त्रितवान् अपि अन्नं निर्मितवान् निमन्त्रितवान् ते द्वे छात्रे इदानीं तेषां संस्कृतज्ञानं पर्याप्तम् एतत् कथाश्रवणाय अस्या कक्ष्या श्रवणाय तेषां ज्ञानं पर्याप्तं परन्तु ओल्गा सा अतिथिरूपेण आगतवती परन्तु अहं चिन्तयामि तस्याः उत्सुकम् एतत् सर्वं श्रुत्वा श्रुत्वा तस्याः उत्सुकं भविष्यति सा नूनं तस्याः प्रवृत्तिः भवति तस्याः प्रगतिः भवति शीघ्रतया भूयात् इति ममापि अभिप्रायः महान् सन्तोषः यतोहि संस्कृतप्रोत्साहकाः एतादृशाः बहुत्र सन्ति इति तु अतीव प्रमोदावहः विषयः संस्कृतं पठन्तु मम एकः एव अभिप्रायः आशयः यदि ये पठितुम् इच्छन्ति यत् साहाय्यं मया अल्पशः अपि यदि कर्तुं शक्यते चेत् तर्हि करणीयम् अस्माभिः इति तावदेव मम अभिप्रायः मम आशयः अतः एव अयं प्रयत्नः अपि तदर्थमेव धन्यवादः एवमेव भगवतः शास्त्रसंरक्षणमपि अस्माकं कर्तव्यमस्ति भगवद्विषयकज्ञानप्रसारणमपि अस्माकं कर्तव्यम् अस्माकं गुरुचरणानामपि आशयः ये जिज्ञासवः सन्ति तान् सर्वानपि अहं यत्किञ्चित् मया यत्किञ्चित् कथितुं शक्यते चेत् तदत्र उपस्थापयितुम् इच्छामि एतत् महत् महत् सौभाग्यम् अस्माकं यत् एतादृशाः भवन्तः अस्मान् पाठयन्ति यतोहि एतत् बहु दुर्लभम् अस्ति वस्तुतः बहवः संस्कृत अध्येतॄणाः रूस् भाषया भाषमानः अध्येतॄणाः सन्ति परन्तु तेषां मध्ये न केवलं छात्राणां परन्तु शिक्षकानां संस्कृतशिक्षकानां मध्ये रूस् देशे युक्रेन् देशे बहु अल्पा संख्या येषां ये संस्कृतेन व्यवहारं कुर्वन्ति संस्कृतेन वार्तालापं कर्तुं शक्नुवन्ति इत्यादयः एतत् बहु विरलाः एव केचित् एव जनाः अत एव भवन्तः सूक्ष्मपरिचयं यदि कर्तुं शक्यते चेत् तर्हि संस्कृतभाषायाम् एकदा वा अन्यस्मिन् दिने वा कर्तुं शक्यते किं न सर्वं स्पष्टम् अहम् अग्रे अनुवादं करिष्यामि चिन्ता मास्तु अहं अहं वस्तुतः अहं मया ज्ञायते यत् इतोपि भवतः भवान् यत् बहु सरलतया प्रवचनं प्रकुर्वते इतोपि एतत् यदि केचित् कोऽपि
Пурвам Багу нашу таван итопи авагаманам каштакам кричрам бхавати. Атева ахам этот моя гьятам. И паранту ахам тешам уцукая асмакам е чатра иданим санкья. Тешам уцукая ахам нимантритаван. Атева чинтамасту эшага ким нама Пракрит эшага маргага этадришага эва. Пурвам пратхаматага атьянта кинчит эва спаштам. Паранту пунага абьяса критва этот адикам вардхате гьянам. Этот моя этена маргена вастутага гатам. От эва агам этот спаштам авагачами. अधुना समापयामः अग्रिमे कक्षायां वयं सर्वे मिलामः इति उक्त्वा विरमामि. अस्तु, धन्यवादः. नमो नमः. नमांसि. समानमे. Cuando hay algo.